वां वीं ॐ वागधीश्वरी क्रां ह्रीं ह्रूं कालिका देवी शां श्रीं शूं मे शुभं कुरु हुं हुं हुंकाररूपिण्यै जं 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 जम्भनादिनी ह्रां ह्रीं ह्रूं भैरवी भद्रे भवान्यै ते नमो नमः अङ्कं चं तं तं पं यं शं ह्रीं धूं ऐं वीं हं शं धियाग्रं त्रोटय दीप्तं कुरु कुरु स्वाहा वां ह्रीं ॐ पार्वती पूर्णा खां ह्रीं हुं खेचरी तथा सां श्रीं सूं सप्तशती देव्या मन्त्रसिद्धिम् कुरुष्व मे इदम् तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् कोपितम् रक्ष पार्वती यस्तु कुञ्जिकया देवी हीना सप्तशतीम् पठे न तस्य जायते सिद्धि शरण्ये रोदनम् यथा।